प्रधानमंत्री नरेंद्र मोदी अद्य गुजरातस्य सूरते विमानपत्तने नवीनस्य एकीकृतस्थात्रभवनस्य उद्घाटनं करिष्यति। प्रधानमंत्री सूरत डायमंड बोर्ड्स इत्येतस्य अपि करिष्यति उद्घाटनम्। प्रधानमंत्री नरेंद्र मोदी अद्यतः स्वसंसदीय क्षेत्रस्य वाराणस्याः द्विदिवसीय यात्रां करिष्यति। प्रधानमंत्री अद्य वाराणस्यां विकसित भारत संकल्प यात्रायां भविष्यति सम्मिलितः। सायंकाले नमो घट्टे काशी तमिल संगमम् इत्येतस्य कार्यक्रमस्य अपि करिष्यति उद्घाटनम्। कुवैत देशस्य प्रशासकस्य अमीर शेख नवाफ अल अहमद अल सबह इत्येतस्य गतदिने निधनम् अभवत्। प्रधानमंत्री नरेंद्र मोदी शोकम् अभिव्यक्तवान्। भारते अद्य एकदिवसात्मकः राजकीयः शोकः घोषितः अस्ति। दक्षिण तमिलनाडु केरलयोः विभिन्न स्थानेषु आसोमवासरं महती वृष्टिः स्यादिति आशंका। मौसम विभागः उक्तवान् यत् आगामि 5 दिवसेषु प्रातःकाले पंजाब हरियाणा राज्ययोः विभिन्नेषु स्थानेषु सम्भवति महान् निहारः। अथ क्रीडावार्तासु भारत दक्षिणाफ्रीका दलयोः मध्ये द्वन्द्वत्रयस्य एकदिवसात्मिक्याः श्रृङ्खलायाः प्रथमं द्वन्द्वम् अद्य जयेन सह अग्रेसरणाय भारतीयं दलं प्रवर्तमानम्। खेलो इंडिया पैरा गेम्स इत्येतस्याः क्रीडायाः आद्य संस्करणस्य अद्य अस्ति समापनम्। एकसप्ताहात्मिकासु आसु खेलासु युवप्रतिभाः प्रतिभां प्रदर्शितवन्तः। सर्वाधिकपदकविजेतृदलम् अस्ति हरियाणा शीर्षस्थाने। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य सूरत यात्रायां भविष्यति। तत्र सूरत विमानपत्तनस्थलस्य नवस्य एकीकृतस्य स्थात्रभवनस्य उद्घाटनं करिष्यति। एतत् स्थात्रभवनं सूरतनगरस्य प्रवेशद्वारमस्ति। अतः एतत् स्थानीय संस्कृतिरिक्थसम्बद्धाभिः आकृतिभिः निर्मितमस्ति। अत्रान्तरे प्रधानमंत्री नरेंद्र मोदी तत्र सूरत डायमंड बोर्ड्स इत्येतस्य अपि उद्घाटनं करिष्यति। एतत् अन्ताराष्ट्रिय वज्ररत्नस्य आभूषणानां च व्यवसायार्थं विश्वस्य बृहत्तमम् आधुनिकं च केन्द्रं भविष्यति। एतत् अपरिपक्वैः परिष्कृतैः च वज्ररत्नैः सह आभूषणव्यापारस्य वैश्विकं केन्द्रं भविष्यति। आयातनिर्याताय विनिमये अत्याधुनिकं सीमाशुल्क निकास्रिगतं मूलाभूषणव्यवसायाय च आभूषणानां बृहदापणानाम् अन्ताराष्ट्रियकोषागारस्य सुविधाः अत्र सम्मिलिताः भविष्यन्ति। धर्मात्मा ज्ञाननगरी काशी भगवतः रामेश्वरस्य धरातः तमिलनाडुतः आगच्छतां स्वविशिष्टातिथीनां स्वागताय पूर्णतः सन्नद्धा अस्ति। अयम् अवसरः काशी तमिल संगमस्य द्वितीय संस्करणस्य अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य नमो घट्टे 23-द्विसहस्राब्दस्य काशी तमिल संगमम् इत्येतस्य कार्यक्रमस्य उद्घाटनं कुर्यात्। अथापि प्रधानमंत्री वाराणस्यां सर्ववेदमन्दिरस्य उद्घाटनकार्यक्रमे अपि भवेत् सम्मिलितः। विकसित भारत संकल्प यात्राम् अपि पश्येत्। अवधेयं यत् एतस्मिन् दक्षिणवर्ति भारतात् प्रायः 1500 अतिथयः भविष्यन्ति सम्मिलिताः। कार्यक्रमे 240,000 पञ्जीकृताः जनाः सन्ति। एते 7 विशिष्ट संगमं रेलयानैः काशीम् आगच्छन्ति। एकं भारतं श्रेष्ठं भारतम् इत्येतस्य अभियानस्य एतस्याः विशिष्टयोजनायाः शिक्षामन्त्रालयेन IIT मद्रास् काशी हिन्दू विश्वविद्यालययोः च संयुक्तप्रयासैः आयोजनं क्रियते। 15 दिनात्मक कार्यक्रमस्य समापनं डिसेम्बर मासस्य 30 दिनाङ्के अगस्त्यमुनेः जन्मदिवसस्य अवसरे भविष्यति। कुवैत देशस्य प्रशासकस्य अमीर शेख नवाफ अल अहमद अल सबह इत्येतस्य गतदिने अर्थात् शनिवासरे निधनम् अभवत्। सः 86 वर्षदेशीयः विगतेभ्यः 3 वर्षेभ्यः सत्तायाम् आसीत्। तदीयनिधने भारते अद्य एकदिवसात्मकः राजकीयः शोकः घोषितः अस्ति। प्रधानमंत्री नरेंद्र मोदी शेख नवाफ इत्यस्य निधने शोकम् अभिव्यक्तवान्।
सामाजिके एक्स इति सन्देशपटले प्रधानमन्त्री उक्तवान् यत् शेख नवाफ इत्येतस्य निधनं विज्ञाय महत् दुःखम् अभवत्। वयं राजसिक परिवारं कुवैत् देशीय जनान् च प्रति संवेदनाः व्यक्तीकुर्मः। केरलस्य बहुचर्चिते सबरीमाला तीर्थस्थले कुप्रबन्धनेन भूयमान समस्यानां सन्दर्भे केन्द्रीय संस्कृतिमन्त्रालयः चिन्तां व्यक्तीकृतवान्। केन्द्रीय संस्कृतिमन्त्री जी किशन रेड्डी केरलस्य मुख्यमन्त्रिणे लिखितपत्रे उक्तवान् यत् सबरीमालां गच्छन्तः श्रद्धालवः समस्याः सम्मुखीकुर्वन्ति। भक्तानां समस्याः दूरीकरणाय राज्यप्रशासनेन पर्याप्तसंख्यायां कर्मचारिणः मन्दिरव्यवस्थापकाः च विधातव्याः। रेड्डी उक्तवान् यत् प्रशासनेन ते उपायाः विधातव्याः येन श्रद्धालुभिः दर्शन पूजन प्रतीक्षा अल्पा क्रियेत। केन्द्रप्रशासनस्य प्रमुखयोजनानाम् आजनसामान्यं जागरूकतां विधातुं विकसित भारत संकल्पयात्रा समस्तदेशे आयोज्यते। अत्र क्रमे प्रधानमन्त्री नरेन्द्र मोदी ह्यः दृश्यश्रव्यमाध्यमेन राजस्थान, मध्यप्रदेश, छत्तीसगढ़, तेलंगाना, मिजोरम राज्येषु विकसित भारत संकल्पयात्रां हरितपताकां प्रादर्शयत्। अवधेयं यत् निर्वाचनकारणात् इयं यात्रा नासीत् समारब्धा। एतदवसरे सः लाभार्थिभिः समं संवादं कुर्वन् तत्रोपस्थितान् जनान् अपि सम्बोधितवान्। तेन उक्तं यत् मोदी प्रशासनं युवकान् नारीशक्तिं च शक्तान् करोति। यत्र अपरेभ्यः आशा निराशात्वेन परिणमते तत्र मोदी नियतत्वम् आरभते। प्रधानमन्त्री नरेन्द्र मोदी गतदिने नवदिल्ल्याम् ओमान् देशस्य सुल्तान् इति पदासीनं हैथम बिन तारिक इत्यमुं देहली स्थिते हैदराबाद भवने सम्मिल्य द्विपक्षीयं संवादं समाचरितवान्, यत्र नौवहन, व्यापार, निवेशान्तरिक्ष, वित्तीय प्रौद्योगिकी सन्निभेषु क्षेत्रेषु सहयोग समेधन विषयाः सम्मिलिताः आसन्। अत्रान्तरे प्रधानमन्त्री मोदी उक्तवान् यत् वयं भवतां स्वागतं कुर्वन्तः प्रसीदामः। ऐतिहासिकं च दिनमिदं यतो हि भवान् 26 वर्षान्ते राजकीययात्रायाम् उद्दिश्य भारतं समागतः। उपवेशनानन्तरं विदेशसचिवः विनय मोहन क्वात्राः वार्ताहरान् सूचितवान् यत् उभौ अपि नेतारौ आतङ्कवादसमस्याम् आलक्ष्य चिन्तां प्रकटितवन्तौ। सहैव ऊर्जा सुरक्षा, विशेषतः हरितोर्जा क्षेत्रेषु सहयोगम् अवलम्ब्य अपि चर्चा समाचरिता। विदेशसचिवः उक्तवान् यत् मन्त्रणावधौ नेतृद्वयं क्षेत्रीयेषु अन्ताराष्ट्रियप्रकरणेषु अपि विचारादानप्रदानं कृतवत्। तेन कथितं यत् हैथम बिन तारिक इत्येतस्य भारतयात्रायाः प्राक् देशद्वयमध्ये सूचना प्रौद्योगिकी, संस्कृति, वित्तीयापराधनिवारणसम्बद्धानि अनेकानि सन्धिपत्राणि अपि हस्ताक्षरितानि आसन्। ध्येयं यत् ओमान् देशस्य सुल्तान् इति पदासीनः हैथम बिन तारिक इत्येषः 3 दिनात्मिकीं राजकीययात्राम् उद्दिश्य प्रथमं तावत् भारतं समागतः अस्ति। तेन सह वरिष्ठमन्त्रिणाम्, अधिकारिणां च उच्चस्तरीयं प्रतिनिधिमण्डलमपि भारतयात्रारतम् अस्ति। दक्षिणतमिलनाडु केरलयोः विभिन्नेषु स्थानेषु आसोमवासरं महती वृष्टिः स्यादिति आशंका क्रियते। मौसम विभागतः उक्तवान् यत् आगामिषु 5 दिवसेषु प्रातःकाले पञ्जाब, हरियाणा राज्ययोः विभिन्नेषु स्थानेषु महान् निहारः अपि सम्भवति। राष्ट्रियराजधान्यां शीतप्रकोपः अपि प्रवर्धते एव। जयपुरे विकसित भारत संकल्प यात्रा कार्यक्रमे राजस्थानस्य मुख्यमन्त्री भजनलाल शर्मा उक्तवान् यत् महिलाः, बालकाः च सुरक्षिताः तिष्ठेयुः इत्येतत् सुनिश्चेतुम् अस्मत्प्रशासनं कार्यं करोति। तेन उक्तं यत् प्रदेशे भ्रष्टाचारं प्रति शून्यभावस्य नीतिषु कार्यं विधास्यते। महिलाएं और बालिका उनकी सुरक्षा सुनिश्चित हो, निश्चित रूप से हमारी ये सरकार इसके लिए काम करेगी। यही नहीं, मैं आपसे कहना चाहता हूं कि प्रदेश में जिस तरह से भ्रष्टाचार, निश्चित रूप से हम जीरो टॉलरेंस पर काम करने वाले हैं
भारतीय जनता पार्टी जो कहती है वो करती है। और मैं आपको बताना चाहता हूं कि जो प्रदेश के अंदर कानून व्यवस्था सुरक्षा ये हमारा संकल्प है। भारत दक्षिणाफ्रीका दलयोः 20-20 श्रृंखला 1-1 अंकेन समीकृता अभवत्। ततः अद्य प्रभृति द्वन्द्वत्रयस्य एकदिवसात्मिक्याः श्रृंखलायाः प्रथमं द्वन्द्वम् आरभते। जयेन सह अग्रे सरणाय भारतीयं दलं क्रीडेत। खेलो इंडिया पैरा गेम्स इत्येतस्याः क्रीडायाः आद्य संस्करणस्य अद्य समापनम् अस्ति। एकसाप्ताहिक्यासु आसु खेलासु युवप्रतिभाः प्रतिभां प्रदर्शितवन्तः। हरियाणा सर्वाधिकपदकविजेतृदलं शीर्षस्थाने अस्ति। अतः प्राक् खेलो इंडिया पैरा गेम्स इत्येतासां क्रीडासु ह्यः क्रीडितायां पुरुषवर्गस्य प्रथमश्रेण्याः पैरा टेबल टेनिस स्पर्धायां तमिलनाडो जेडी मदान स्वर्णपदकं विजितवान्। रजतपदकं मयंक श्रीवास्तवः, कांस्यपदकं च अल्पेशः संदीप डांगी इत्येताभ्यां जितवत्। पैरा टेबल टेनिस महिला वर्गस्य 1-3 श्रेण्यां गुजरातस्य सोनल पटेलः स्वर्णपदकं विजितवती। प्रतियोगितायाः रजतपदकं बिहारस्य विद्याकुमारी, कांस्यपदकं च राजलक्ष्मीः अरुणा विजितवत्यौ। पैरा टेबल टेनिस महिला वर्गस्य 5 श्रेण्यां गुजरातस्य की शीतलबेन दर्जी स्वर्णपदकं विजितवती। प्रतियोगितायाः रजतपदकं बिहारस्य भारतीबेन, कांस्यपदकं च संगीताबेन मनीषा विजितवन्तः। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।